उच्चैः स्वरैर्जयस्वामि उच्चैः स्वरैर्जयस्वामि उच्चैः स्वरैर्जयस्वामि नारायणेति भक्तितः नारायणेति भक्तितः नारायणेति भक्तितः सतालिवादनं गेयं सतालिवादनं गेयं सतालिवादनं गेयं स्थिरेण चेतसा तदा स्थिरेण चेतसा तदा स्थिरेण चेतसा तदा उच्चैः स्वरैर्जयस्वामि नारायणेति भक्तितः सतालिवादनं गेयं स्थिरेण चेतसा तदा उच्चैः स्वरैर्जयस्वामि नारायणेति भक्तितः सतालिवादनं गेयं स्थिरेण चेतसा तदा उच्चैः स्वरैर्जयस्वामि नारायणेति भक्तितः सतालिवादनं गेयं स्थिरेण चेतसा तदा